भजे व्रजेकमण्डनं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव नन्दनन्दनं सुविद्यगोचमस्तकं सुनादवेणुहस्तकम् अनङ्गरङ्गसागरं नमामि कृष्णनागरम् अनङ्गरङ्गसागरं नमामि कृष्णनागरम् मनोजगर्वमोचनं विशाललोललोचनं विदूतगोपशोचनं नमामि पद्मलोचनं करारविन्दबोधरं स्मितावलोकसुन्दरं महेन्द्रमानदारणं नमामि कृष्णवारिणं कदम्बसूनकुण्डलं सुचारुगण्डमण्डनं व्रजङ्गनेकवल्लभं नमामि कृष्णदुर्लभं यशोदया समोदया सगोपया सरं दयायुतं सुखैकदायकं नमामि गोपशनायकं सदैव पादपङ्कजं मदीयमानसे निजं दधानमुक्तमालकं नमामि नन्दबालकं समस्तदोषशोषणं समस्तलोकपोषणं समस्तगोपमानसं नमामि नन्दलालसम् भुवो भरावतारकं भवाब्धिकर्णधारकं यशोमतीकिशोरकं नमामि चित्तचोरकं दृगन्तकान्तभङ्गिनी सदा सदालसङ्गिनं दिने दिने नवं नवं नमामि नन्दशम्भवं गुणाकरं सुखाकरं कृपाकरं कृपापरं सुरद्विखन्निकन्दनं नमामि गोपनन्दनं नवीनगोपनागरं नवीनकेटलिम्पटं नमामि मेघसुन्दरं तडित्प्रभालसट्पटं समस्तगोपनन्दनं हृदम्बुजैकमोदकनं नमामि कुञ्जमध्यकं प्रसन्नभानुशोभनं निकामकामदायकं दृगन्तचारुषायकं मृषालवेणुगायकं नमामि कुञ्जनायकम् विदग्धगोपिका मनोज्ञतल्पशायिनं नमामि कुञ्जकानने प्रवेद्यवनिपायिनं किशोरकान्तिरञ्जितं दृगञ्जनसुशोभितं गजेन्द्रमोक्षकारिणं नमामि श्रीविहारिणं यदा तदा यथा तथा तथैव कृष्णसत्कथा मया सदैव गीयतां तथा कृपा विधीयतां प्रमाणिकाष्टकद्वयं जपत्यधीत्य यः पुमान् भवेत् स नन्दनन्दने भवे भवेषु भक्तिमान् भवे भवे नन्दने भवे भवेषु भक्तिमान् श्रीशङ्कराचार्यं श्रीकृष्णाष्टकम्।